संस्कृत शिक्षणे भवतां हार्दिकं स्वागतम्। षष्ठी कक्षायाः द्वितीयः पाठः आकारान्त स्त्रीलिङ्गः। संस्कृत भाषायां त्रयः लिङ्गाः सन्ति: पुल्लिङ्गः, स्त्रीलिङ्गः, नपुंसकलिङ्गश्च। पुल्लिङ्गः, स्त्रीलिङ्गः, नपुंसकलिङ्गः। यस्य शब्दस्य अन्तिमे उच्चारणे आ तिष्ठति तत् आकारान्त पदम्। आकारान्त पदे अन्तिमः वर्णः आ इति भवति। अत्र सीतापदे अन्तिमः वर्णः आ अस्ति, अतः सीता इति पदम् आकारान्त स्त्रीलिङ्गः। इदानीम् अन्यानि उदाहरणानि आकारान्त पदस्य अत्र लिखितानि सन्ति। अस्य एतेषां शब्दानाम् उच्चारणं भवन्तः अपि कुर्वन्तु। वदतु। बालिका, माला, शिक्षिका, वाटिका, वीणा, द्विचक्रिका, लता, मक्षिका, गायिका, अध्यापिका, पत्रिका, कोकिला, चित्रकला, शोभा, वृद्धा, राधा, सीता, विद्या, कक्षा, परीक्षा, महिला, रोटिका, खटवा, प्रयोगशाला। अब आप अपने सखियों के नाम याद करें और पता करें कि उसके नाम आकारांत है या इकारांत है। यदि आकारांत शब्द मिले तो उन शब्दों को अपनी इस सूची में लिख लीजिए। मुझे विश्वास है कि आपके जितने भी सखियों के नाम होंगे वे या तो आकारांत होंगे और या तो इकारांत होंगे। आकारांत शब्दों के जो शब्द मिले वे अपने नोटबुक में यहाँ पर लिख लीजिए। इदानीं वचनस्य प्रयोगः। संस्कृत भाषायां त्रयः लिङ्गाः, प्रत्येकस्य शब्दस्य त्रीणि वचनानि: एकवचनं, द्विवचनं, बहुवचनम्। अत्र बालिका एकवचने, बालिके द्विवचने, बालिकाः इति बहुवचने। प्रत्येकस्य शब्दस्य वचनानि सन्ति: एकवचनं, द्विवचनं, बहुवचने। एकवचने बालिका, द्विवचने बालिके, बहुवचने बालिकाः। इदानीं कर्तृपद क्रियापद प्रयोगः अपि ज्ञातव्यः। अत्र बालिका इति कर्तृपदम् अस्ति। बालिका किमस्ति? कर्तृपदम्। हस धातोः प्रयोगं कृत्वा वर्तमानकाले हसति इति पदं भवति। बालिका हसति। हसति इति क्रियापदमस्ति, बालिका अत्र कर्तृपदं। संज्ञा वर्तते बालिका। हस धातोः प्रयोगं कृत्वा वर्तमानकालिके हसति भवति। एवं वाक्यं भवति बालिका हसति। एतादृशः एतादृशम् अन्यम् उदाहरणमपि अस्माभिः ज्ञातव्यम्। अत्र एका बालिका अस्ति। एषा बालिका धावति। अहम् इदानीं प्रश्नं पृच्छामि। भवान् वदतु, भवती च वदतु, बालिका किं करोति? अत्र बालिका किं करोति? एषा बालिका किं करोति? भवती उत्तरं ददातु। बालिका धावति। अत्र बालिके स्तः, बालिके किं कुरुतः? बालिके धावतः। शोभनम्। अत्र बालिकाः सन्ति। एताः बालिकाः सन्ति। एताः बालिकाः किं कुर्वन्ति? बालिकाः धावन्ति। अत्र एका एव बालिका अस्ति। बालिका किं करोति? बालिका पिबति। एषा बालिका पिबति।
अत्र बालिके स्तः द्वे अत्र एका बालिका अस्ति। एषा बालिका किं करोति? बालिका पिबति। अत्र द्वे बालिके स्तः। एते बालिके किं कुरुतः? बालिके पिबतः। अत्र बालिकाः सन्ति, अनेकाः बालिकाः सन्ति। एताः बालिकाः सन्ति। अत्र एताः बालिकाः किं कुर्वन्ति? बालिकाः पिबन्ति। जलं पिबन्ति, दुग्धं पिबन्ति, रसं पिबन्ति, तक्रं पिबन्ति, किमपि पिबन्ति। बालिकाः पुस्तकं पठति। अत्र बालिका किं करोति? बालिका पुस्तकं पठति। बालिके किं कुरुतः? बालिके पुस्तकं पठतः। बालिकाः किं कुर्वन्ति? बालिकाः पुस्तकानि पठन्ति। बहुवचने सन्ति, एताः बालिकाः पठन्ति। अत्र वने एका बाला नृत्यति। वने एषा बाला किं करोति? बाला नृत्यति। अत्र द्वे बालिके स्तः। एते बालिके किं कुरुतः? बालिके नृत्यतः। अत्र बालिकाः किं कुर्वन्ति? बालिकाः नृत्यन्ति। एषा किं करोति? एषा अजा एषा कूदति। एते किं कुरुतः? एते अजे एते कूर्दतः। अजाः किं कुर्वन्ति? अत्र अजाः कूर्दन्ति। एषा किं करोति? एषा नौका एषा तरन्ति। एषा तरति। नौका एकवचने अस्ति, अतः एकवचने अस्य प्रयोगः। एषा तरति। वदतु। एषा तरति। जले नौका जले वहति। अत्र अन्या अपरा नौका अस्ति, तटे अस्ति। अपरः तटे अस्ति। एका जले तरति, एका तटे अस्ति। अत्र अपरा एका जले तरति, अपरा तटे अस्ति। एते के? एते नौका। एते नौके। वदतु। एते नौके। एते किं कुरुतः? एते तरतः। एताः काः? एताः नौकाः। एताः किं कुर्वन्ति? एताः तरन्ति। सागरजले नौकाः अत्र तरन्ति। एषा का? एषा धरा। एषा किं करोति? एषा घूर्णति। एषा घूर्णति। एषा का अस्ति? एषा घटिका अस्ति। एषा घटिका अस्ति। घटिका भित्तौ स्थापितं भवति। चित्रे काः काः सन्ति? अत्र भवन्तः वदन्तु। चित्रे काः काः सन्ति? अत्र काः सन्ति? चित्रे घटिका अस्ति। घटिकाः सन्ति। चित्रे घटिकाः सन्ति। चित्रे अन्या चित्रे स्थितवर्तिका अस्ति। सन्ति। यदि बहुवचने भवति तर्हि सन्ति, यदि एकवचने अस्ति तर्हि अस्ति। यदि एका घटिका अस्ति तर्हि एका घटिका अस्ति। द्वे घटिके स्तः। घटिकाः सन्ति। बहुवचने अस्य प्रयोगः किं भवति? सन्ति। अस्ति, स्तः, सन्ति। अग्रे। एषा दोला अस्ति। अस्ति एका दोला अस्ति, अतः अस्ति प्रयोगः। एषा का अस्ति? एषा चटका अस्ति। हाँ, एकवचने अस्ति, अर्थात एकवचने अस्ति इति प्रयोगः भवति।
एकवचने अस्ति, द्विवचने स्तः, बहुवचने सन्ति। इदानीं कोष्ठकात् उचितं पदं चित्वा अभ्यासपुस्तिकायाम् एतेषां प्रश्नानाम् उत्तराणि लिखन्तु। प्रथमः प्रश्नः, कोष्ठकात् चित्वा वदतु। भवती वदतु। चरतः। अजय चरतः। अजय चरतः। सन्ति। द्विचक्रिकाः सन्ति। चलति। नौका चलति। अस्ति। सूचिका अस्ति। सूचिका एकवचने, सूचिकाः बहुवचने अस्ति, अतः सूचिका अस्ति। उत्पतति। मक्षिका उत्पतति। कूजतः। वदतु। कोकिला कूजतः। अशुद्धमस्ति। अत्र द्विवचने कोकिले, कोकिले कूजतः। चलन्ति। पिपीलिकाः चलन्ति। अत्र अन्ति बहुवचने अस्ति, पिपीलिकाः चलन्ति। शुद्धोत्तरम्। इदानीम् अधोलिखितानां बहुवचनरूपाणि पुस्तिकायां लिखन्तु। इदानीं भवती वदतु। लता लताः। माला मालाः। दोला दोलाः। बाला बालाः। नौका नौकाः। चटका चटकाः। दोला दोलाः। कथा कथाः। छात्रा छात्राः। इदानीं सर्वनाम प्रयोगः। यदि कोई वस्तु, व्यक्ति या स्थान दूर पर हो, दूर में हो स्त्रीलिंग शब्द, तो दूर में रहने पर हम उस स्त्रीलिंग शब्द के लिए दूर में रहने पर सा ते ताह सर्वनाम उस संज्ञा के साथ जोड़ देंगे। एक वचन में जोड़ेंगे सा बालिका, द्विवचन में जोड़ेंगे ते बालिके और बहुवचन में ताह बालिका। इसी तरह नजदीक होने पर हम उसके लिए प्रयोग करेंगे एषा बालिका, एषा एते एताः। ऐसा एक वचन में करेंगे, एते द्विवचन में और एताः बहुवचन में। अब इसी प्रकार इन प्रश्नों के उत्तर आपको देना है। सबसे पहले आप ये बताइए कि रिक्त स्थान में दिए गए इस क्रियापद के क्या वचन हैं। इस वचन को बोलिए। धावन्ति बहुवचन। दोलतः द्विवचन। यदि तः अस्ति तर्हि द्विवचन। चलन्ति बहुवचन। कूजतः द्विवचन। लिखति एकवचन। नृत्यति एकवचन। नृत्यन्ति बहुवचन। धावन्ति बहुवचन। पतति एकवचन। पचति एकवचन। इदानीम् अत्र वाक्यानि सन्ति। एतेषां वाक्यानां प्रयोगं सर्वनामपदैः कर्तव्यम्। अत्र सा ते ताः, यहाँ पर सा ते ताः सर्वनाम दिया हुआ है। सा ते ता सर्वनाम का प्रयोग करते हुए इस रिक्त स्थान की पूर्ति करना है। पहला वाक्य है महिला धावती, तो महिला के लिए हमने यहाँ पर ताह प्रयोग किया। क्यों किया? क्योंकि महिला शब्द बहुवचन था, तो जो कर्ता के जो वचन होंगे, क्रिया के भी वही वचन होंगे। अब महिला बहुवचन है, इसीलिए यहाँ पर सा ते ताह बहुवचन प्रयोग किया। सा एक वचन, ते द्विवचन और ताह बहुवचन। ये आपको याद रखना है हमेशा। सा ते ताह 4-5 बार बोल के याद कर लीजिए। सा ते ताह, और इसके साथ ये याद कर लीजिए ती तह अंति। सा ती ते तह ताह अंति। इस प्रकार इन वाक्यों को पूरा करें। जवनिके दोलतः ते दोलतः। पिपीलिकाः चलन्ति ताः चलन्ति। चटके कूजतः ते कूजतः। लेखिका लिखति सा लिखति। नायिका नृत्यति सा नृत्यति। बालिका नृत्यन्ति बालिकाः नृत्यन्ति ताः नृत्यन्ति। शोभनम्। धाविकाः धावन्ति
ताः धावन्ति शोभनम। मक्षिका उत्पतति। सा उत्पतति। प्यारे बच्चों, अभी आपने सर्वनाम शब्द का प्रयोग सीखा। इन सर्वनाम शब्द में स्त्रीलिंग के प्रयोग सीखा आपने। सा ते ताह का प्रयोग किस तरह किया जाता है और किस तरह वाक्य उसके बनते हैं, ये अभी आपने सीखा। इसे अपने नोटबुक में लिख लीजिए और बार बार अभ्यास कीजिए और अपनी परीक्षा की दृष्टि से इसकी तैयारी कीजिए। बहुत ही अच्छा आपने प्रयास किया और इस तरह प्रयास करते रहिए, आप संस्कृत सीख जाएंगे। बहुत बहुत धन्यवाद। धन्यवादः। पुनर्मिलामः। सर्वेभ्यो धन्यवादः।